अद्य वयं चर्चां विधास्यामः शोध प्रविधीनाम्। अद्यतनः विषयः वर्तते शोध प्रविधि विमर्शः। तर्हि शोध प्रविधिः कः इति विचारणायां शोधः अस्माभिः विचारितं शोधः कः। तर्हि शोधः कः इति यदा विचार्यते तर्हि शोध इत्यत्र किमपि एकं कर्म नास्ति। यथा कश्चित् कथयति अहं स्नानं करिष्यामि, तो स्नानम् एकं किमपि कर्म नास्ति, बहूनां कर्मणां समूहः तत्र वर्तते। तत् स्नान कर्म इति अंगी कर्म, अंगानि बहूनि सन्ति, तत्र अंगांगी संबंधः विधीयते। यदा अंगानां संपादनं भवति तदा स्वयमेव अंगी संपादनं भवति। यथा शरीरं किमपि नास्ति, अस्माकं शरीरं किमपि नास्ति। यदि प्रश्नः अस्ति इदं मम शरीरं, तर्हि यदि हस्तस्पर्शद्वारा यदि कश्चित् दर्शयति इदं मम शरीरं, यत्र हस्त प्रक्षेपं करोति तद् अंगभूतमेव भवति। सर्वांगानि मिलित्वा किमपि शरीरं भवति। तथैव शोधः अपि किमपि एकं कर्म नास्ति, बहूनां कर्मणां समूहः वर्तते, समुदायः वर्तते। स समुदायः शोध इति नाम्ना ज्ञायते। शोधे किं भवतु इति अस्माभिः पूर्वमेव विचारितं। नावीन्यं स्यात्, प्रासंगिकं स्यात्, उपयुक्तं स्यात्, गंभीर प्रतिपादनं स्यात्, प्रासंगिकं स्यात् इत्यादि शोधस्य स्वरूप विषये अस्माभिः विचारितम्। तर्हि यदा यथा प्रश्न भवति, किं मीमांसायां प्रश्नः आयाति, अंगत्रयं तत्र अपेक्षते, किं भावयेत्, केन भावयेत्, कथं भावयेत्। किं भावयेत्, केन भावयेत्, यदा एतयोः प्रश्नयोः उत्तरं दीयते तदा शोधः आयाति। किं भावयेत्, प्रश्नः अस्ति ध्वनि क्या है, यदि यस्य उत्तरं दीयते तर्हि शोधः। ध्वनि कैसे काव्य की आत्मा है, एतस्य उत्तरं दीयते तदा शोधः। यदा कथं भावाकांक्षायाः संपूर्ति क्रियते तदा तत्र प्रविधिः आयाति। कथम एतत्, विधिः कः तत्र, केन रूपेण एतत् प्रतिपादनीयम्, तदा विधि यत्र प्रतिपाद्यते सः प्रविधि शोध प्रविधि भवति। तर्हि कः विधि वर्तते, तर्हि बहूनि कर्माणि भवन्ति। यदा शोध समस्यायाः प्रथमं निर्धारणं करणीयं भवति, तो शोध समस्या कथं निर्धारणीया, तत्रापि प्रविधि। शोध समस्या को फार्मुलेट करने की भी विधि है, तत्र विधि। शोध प्रश्न निर्माणस्यापि विधि। अतः बहवः शोध प्रविधयः सन्ति। यतो हि समस्या निर्धारणस्य विधि, सर्वेक्षणस्य विधि, शोध प्राक्कल्पनायाः विधि, शोध संरचनायाः विधि,
उदाहरणानां व्यवस्थितीकरणस्य विधि, सामग्री संकलनस्य विधि, व्याख्यायाः विधि, सामान्यीकरणस्य विधि। तर्हि बहवः प्रविधयः तत्र आयान्ति। बहूनां प्रविधीनां यदा मेलनं क्रियते तदा शोध प्रविधिः निर्मीयते। अतः एकः प्रकारः नास्ति। अतः प्रविधि अनुसरणीयः वा न अनुसरणीयः। यदि प्रविधि न अनुश्रियते, किमपि एवमेव क्रियते, तदा तत् फलदायकं न भवति। यदि समस्या निर्धारणमपि स्वमनसा क्रियते, यथेक्षं क्रियते, तदा तत् फलम् अस्माभिः न प्राप्स्यते। अतः सर्वेषां कर्मणां कश्चन कर्म विधि होती, कार्य विधि होती। मेथोडोलॉजी इत्यस्य अयमेव अर्थः। कर्म विधि, कथं कर्म करणीयं, मेथड्स। गीतायाम् उक्तम् अस्माकं सर्वेषां मनुष्याणां कृते यत् कथं कार्यं करणीयं। बहवः जनाः जीवने स्वैरं चलन्ति, कामपि पद्धतिं न अनुसरन्ति। तदा तत्र लिखितं ये शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्य व्यवस्थितौ। अतः किमपि करणीयं तत् विधिना करणीयम्। यह विधि, यह संपादन प्रकारः वर्तते, तेनैव प्रकारेण कस्यचित् कर्मणः संपादनं करणीयम्। यह न तथा करोति तदा फलं न लभते। एवमेव एकः महाभारतस्य श्लोकः वर्तते, योऽयमर्थं कामयते तदर्थं कुरुते तथा। तथा कुरुते, यथा करणीयं। स सर्वं तदवाप्नोति न चेदर्धात् निवर्तते। सर्वं तदवाप्नोति, फलं प्राप्नोति यदि तथा करोति एवं अर्धात् न निवर्तते। यदि मध्ये कार्यं परित्यज्यते अथवा येन प्रकारेण यद् कार्यं संपादनीयं तथा न क्रियते तदा फलं न लभ्यते। अतः शोधस्यापि प्रविधिः वर्तते। तस्य प्रविधेः ज्ञानम् अस्माकं कृते सर्वेषां कृते आवश्यकम्। अन्यदपि एकम् उदाहरणम् अहं दातुम् इच्छामि। व्यासस्य, व्यासेन पूर्वं पुराणम् एकमेव आसीत्। पुराणमेकमेवासीत्, तदा कल्पान्तरेण। वैदिक कल्पे एकमेव पुराणम् आसीत्, ब्रह्मांड पुराणम्। 4 लक्ष कोटि तत्र श्लोकाः आसन्। तदेव तदष्टादशधा कृत्वा भूलोकेस्मिन् प्रकाश्यते। तस्यैव अष्टादशधा विभागः व्यासेन कृतः। केन प्रकारेण कृतः? आख्यानैश्चाप्युपाख्यानैः गाथाभिः कल्पशुद्धिभिः पुराण संहितां चक्रे पुराणार्थ विशारदः। पुराण संहितां चक्रे पुराण संहितानां निर्माणं कृतवान्। तत्र कः प्रविधिः आसीत्? आख्यानैः उपाख्यानैः गाथाभिः कल्पशुद्धिभिः। एतेषां माध्यमेन
एका पुराण संहिता अष्टादशधा विभक्ता व्यासेन। तरी आख्यान पद्धति, उपाख्यान पद्धति, गाथा पद्धति, कल्पशुद्धि पद्धति तेन स्वीकृता। एवमेव तस्य शिष्येण लोमहर्षणेन अन्या पद्धति आविष्कृता यत् तेषां पुराणानां व्याख्यानं करणीयमासीत्। तदा तेन सर्वेपि पुराण विषयाः पंचधा विभक्ता। सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चैव पुराणं पंचलक्षणम्। लक्ष्यते ज्ञायते अनेन इति तल्लक्षणम्। सर्ग विषयः एकत्र कृतः, प्रतिसर्ग विषयः एकत्र कृतः, वंश विषयः वंशानुचरितम् एवं मन्वन्तरादि विषयाः पंचधा तेन समग्रोऽपि पुराण विषयः पंचधा विभज्य एवं संहितानां निर्माणं कृतम्। एकः तेन अन्यः प्रविधिः स्वीकृतः। तथैव अस्माकं शोधे कः प्रविधिः कुत्र कः प्रविधिः अवधारणीयः इति ये शोधे रिसर्च मेथोडोलॉजी मध्ये ये विद्वांसः सन्ति ते विवेचयन्ति, बहुधा विवेचयन्ति। भवन्तः जानन्ति यत् त्रिविधाः प्रायः शोधाः अस्माभिः दृष्टाः। एके वैज्ञानिकाः शोधाः सन्ति, एक्सपेरिमेंटल रिसर्च। तर्हि वैज्ञानिक शोधानां भिन्नः प्रविधि। तदनु सोशल साइंस मध्ये सामाजिक विषयाः सन्ति, तेषाम् अनुसंधान पद्धतिः भिन्ना। तृतीयः विषयः अस्माकं ह्यूमनिटीज विषयाः सन्ति, मानविकीय विषयाः सन्ति, तेषां भिन्नः पद्धति। यतोहि तेषां कृते भिन्नः भिन्नः मार्गः, भिन्नं तेषां भिन्ना तेषां कार्यपद्धति भवति। अतः तत्र भिन्नाः शोध प्रविधयः विद्वद्भिः निर्दिष्टाः सन्ति। प्रथमे शोधे एकस्य नूतनस्य तथ्यस्य आविष्करणं क्रियते, तथ्यान्वेषणं क्रियते। नूतनस्य अज्ञातस्य तथ्यस्य ज्ञानं कार्यते। अतः केन प्रकारेण अज्ञातस्य तथ्यस्य ज्ञानं भवतु, यथा कस्मिंश्चित् क्षेत्रे पेट्रोल अन्वेषणं करणीयं कुर्वन्ति, भूवैज्ञानिकाः गच्छन्ति। तर्हि कथं ज्ञातव्यं यत् अस्मिन् क्षेत्रे किञ्चित् पृथिव्यां वर्तते। अतः ते भिन्नान् प्रकारान् अनुसरन्ति एतद् ज्ञातुम्। अन्वेषणं कुर्वन्ति, उत्खननं कुर्वन्ति, सर्वं विभिन्नानि यन्त्राणि सन्ति, यन्त्राणाम् उपयोगेन अज्ञातस्य तथ्यस्य ज्ञानं कारयन्ति, नूतनं किञ्चित् प्रदर्शयन्ति। यद् अनुपलब्धं भवति तस्य उपलब्धिं कारयन्ति। अथवा कस्यचित् नूतनस्य सिद्धान्तस्य, यथा कोरोना इत्यस्य कृते एकः नूतनः सिद्धान्तः आविष्कृतः टीका द्वारा, यत् शरीरे एतेन एतेन एतत् क्रियते। पूर्वम् एतस्य सिद्धान्तस्य आविष्करणं नासीत्। अतः एतद् एक्सपेरिमेंटल रिसर्च भवति। बहूनां जनानाम् उपरि प्रयोगे, चिकित्सा क्षेत्रे अस्ति तदा बहूनां जनानाम् उपरि प्रयोगः क्रियते, पशूनाम् उपरि प्रयोगः क्रियते। एताः पद्धतयः सन्ति। सिस्टम मेडिसिन, तत्र प्रत्येकं शास्त्रस्य
भिन्न भिन्न अध्ययन प्रकार, शोध प्रकार, विश्लेषण प्रकार। अतः ये एक्सपेरिमेंटल रिसर्च विषयाः सन्ति, तेषां भिन्नः मार्गः। ये अस्माकं विषयाः सन्ति, ह्यूमनिटीज विषयाः सन्ति, तत्र वयं कस्यचित् तथ्यस्य विश्लेषणं कुर्मः, तथ्यस्य आख्यानं कुर्मः। केन प्रकारेण कुर्मः? अव्यक्तस्य व्यक्तीकरणं कुर्मः। कस्यचित् तत्त्वस्य व्याख्यानम् अद्यावधि केनचित् न कृतमासीत्, तदस्माभिः क्रियते। साहित्यशास्त्रे, काव्यशास्त्रे अस्माकं शास्त्राणि अपि त्रिधा विभज्यन्ते। अस्माकं यद् वाङ्मय, अस्माकं यद् रिसर्च अस्ति, टेक्स्चुअल रिसर्च अस्ति, ग्रंथाधारितः शोधः वर्तते। सोशल साइंस मध्ये समाजाधारितः शोधः वर्तते। एवं साइंस मध्ये तु नूतनतया किंचित् निस्सार्यते, तादृशः शोधः वर्तते। अस्माकं ग्रंथाधारितः शोधः त्रिषु भागेषु विभज्यते। अस्माकं ये शोधाः सन्ति, तेषां विभाजनं त्रिषु भागेषु वयं कर्तुं शक्नुमः। यानि शास्त्राणि सन्ति, पुराणं, न्यायमीमांसा, धर्मशास्त्राङ्गमिश्रिताः वेदास्थानानि विद्यानां धर्मस्य च चतुर्दश। तत्र काव्यमीमांसायां लिखितं शास्त्रसमुद्देश्य प्रकरणे इह वाङ्मयं द्विधा विभज्यते, शास्त्रं काव्यं च। शास्त्रं द्विविधं, पौरुषेयम् अपौरुषेयं च। अपौरुषेयं शास्त्रं श्रुतिः, पौरुषेयं शास्त्रं स्मृतिः। तत्र सर्वेषां शास्त्राणां विश्लेषणं क्रियते। पुनः शास्त्राणां लेखनं कथं क्रियते, पद्धतिः का वर्तते, तदा सूत्र पद्धतिः, भाष्य पद्धतिः, तद सूत्रम किम, भाष्यम किम, टीका का, वृत्ति का, पंचिका का, वार्तिकम किम, एतत् सर्वं यतो हि एतत् द्वारा एव शास्त्रं विरच्यते, शास्त्रस्य आविष्करणं क्रियते। ज्ञातस्य तथ्यस्य वादरायणेन ब्रह्मसूत्रम् आदौ न विरचितम्, स तु स्वपितुः अधीतवान्। वादरायणस्य पिता कः आसीत्, कः वक्तुं शक्नोति? व्यासस्य पितुः नाम किम्? कोऽपि वदेत्? कश्चित् वक्तुम् इच्छति? वादरायणस्य पिता कः? व्यासस्य पराशरः वा? पराशरः। पराशरात् व्यासः अधीतवान्, पराशरात् जैमिनिः अपि अधीतवान्। मीमांसायां यदा ब्रह्मा प्रजापते मीमांसां प्रोवाच एवं रूपेण, तर्हि तेन अधीत्य सूत्राणां निर्माणं कृतम्। तर्हि सूत्र एका पद्धति अस्ति। तत्र काव्यमीमांसाकारेण सर्वं विस्तरेण विवेचितं। यदि इंडियन इंटेलेक्चुअल ट्रेडिशन किं वर्तते, तस्य अध्ययनम् अवश्यमेव करणीयं। सर्वाणि शास्त्राणि प्रायः तत्र समुपदिष्टानि। अतः शास्त्राणाम् एका पद्धतिः, शास्त्राणाम् अनुसन्धानस्य एका पद्धतिः। द्वितीयं वर्तते काव्यं। काव्यस्य विश्लेषणस्य काचित् भिन्ना पद्धति। यद्यपि शास्त्राधारिता, काव्य शास्त्राधारिता वा व्याकरण शास्त्राधारिता पद्धति एव तत्र वर्तते, परन्तु काव्यस्य विश्लेषणं किञ्चित् नूतनेनापि प्रकारेण कर्तुं शक्यते। तत्र नूतनमपि काव्यं वर्तते, प्राचीनमपि काव्यं वर्तते। तत्र कवयस्तु बहुविधाः सन्ति। तत्र काव्यकविः, शास्त्रकविः, उभयकविः। तत्र कुमारिलभट्टः शास्त्रकवि, काव्ये शास्त्रं
विरचितवान् श्लोकवार्तिकम्। अतः काव्यानां काचित् सत्यव्रत शास्त्री महोदयानां शोध प्रबंध ए लिंग्विस्टिक एनालिसिस ऑफ रामायण वाल्मीकि रामायण स वाल्मीकि रामायणम अधिकृत्य शोध कार्यं कृतवान्। तर्हि रामायणस्य काव्यस्य लिंग्विस्टिक एनालिसिस कृतवान्, भाषावैज्ञानिकं विश्लेषणं कृतवान्। अतः शास्त्राणां विश्लेषण शोध पद्धतिः भिन्नः विधि तत्र वर्तते, एवं काव्यानां भिन्नः विधि, एवं पाण्डुलिपीनां सम्पादनस्य, यतो यस्माकं पार्श्वे पाण्डुलिपि वाङ्मयमपि वर्तते विशालं, ये ग्रन्थाः अद्यावधि केषामपि पुरतः न सन्ति, तादृशाः ग्रन्थाः अस्माकं पार्श्वे सन्ति, तेषां पाठालोचनं क्रियते, पाठस्य विश्लेषणं क्रियते। अतः टेक्स्चुअल पद्धति का भवतु इत्यत्र त्रिधा अस्माभिः प्रविधीनां भेदः कर्तुं शक्यते। यत् शास्त्राणां विश्लेषणं कथं करणीयं, साहित्यस्य काव्यानां विश्लेषणं कथं करणीयम्, एवं पाठालोचन पद्धति का भवेत् इत्यत्रापि विश्लेषणं कर्तुं शक्यते। भिन्नाः भिन्नाः विचाराः तत्र अस्माकं शास्त्रेषु विचारिताः सन्ति। अतः वयं शास्त्रेषु, स्वकीय शास्त्रेषु अज्ञात तथ्यस्य विश्लेषणं, अनुपलब्धस्य उपलब्धिं यथा साइंस मध्ये क्रियते तथा अपि केचन कर्तुं शक्नुवन्ति, नूतनं किंचित् आविष्कर्तुं शक्नुवन्ति। एवं पाठस्य पाठविषयकं विश्लेषणं कर्तुं तत्र शक्यते तस्य कृते। एवं विचारस्य संपादनं, विचारस्य नूतन आइडिया यद् भवति, विचारः, सिद्धान्तः, थियरी, नूतन थियरी, तस्य यत् कुत्रचित् नासीत् तस्य विश्लेषणम् एवं रूपेण अस्माभिः भिन्न भिन्न शोध पद्धतयः शास्त्रेषु उपयुक्ताः भवन्ति। बहवः विद्वांसः तत्र तान् पद्धतयः अधिकृत्य शोधकर्माणि कुर्वन्ति। यदि यतोहि एकस्य प्रत्येकं कर्मणः शोधम् एकं कर्म नास्ति, बहूनि कर्माणि तत्र सन्ति। अतः प्रत्येकं कर्मणः कृते भिन्नः भिन्नः मार्गः आश्रयणीयः भवति। साहित्य सर्वेक्षणं करणीयं, सर्वे ऑफ लिटरेचर सर्वे करणीयं। सर्वेक्षणं द्विविधं भवति, एकं शोध सर्वेक्षणं भवति, एकं साहित्य सर्वेक्षणं, लिटरेचर सर्वे। यदा अहं शोध प्रश्नान् निर्धारयितुं गच्छामि, अद्य एका मदीया छात्रा एमफिल कृतवती, अधुना कलकत्ता नगरे अस्ति, सा उक्तवती अहं शोध प्रबन्धं निर्मास्यामि, तर्हि शोध प्रस्ताव निर्माणाय किं करणीयं मया, कथम् अहं शोध प्रस्तावं निर्धारयिष्यामि। विषयः निर्धारितः, यत् विषयः वर्तते सेना, राजधर्मे सेना बलमिति, सप्तांगम राज्यं वर्तते, तर्हि एकं सेना अस्ति बलम्। तर्हि सेनायाः किं स्वरूपम्, डिफेन्स तत्र वर्तते, डिफेन्स स्टडीज। अतः सेनायाः स्वरूपं किं वर्तते, इदं कुत्र प्रतिपादितं, धर्मशास्त्रे विशेषतः राजधर्मे। तर्हि धर्मशास्त्रम् एकं विशालं क्षेत्रं, संपूर्णे धर्मशास्त्रे एतस्य वर्णनं नास्ति। धर्मशास्त्रं त्रिधा विभज्यते,
आचाराध्यायः, व्यवहाराध्यायः, प्रायश्चित्ताध्यायः। अतः न आचाराध्याये न प्रायश्चित्ताध्याये अपितु व्यवहाराध्याये एष आचाराध्याये एषः विषयस्य। यतो हि व्यवहाराध्याये तु न्याय प्रक्रिया वा विनानार्थावसन्देहे हरणम हार उच्यते, नाना संदेह हरणात् व्यवहार इति स्मृतः। अतः व्यवहाराध्याये तो सेनायाः वर्णनम नास्ति, न प्रायश्चित्ताध्याये अपितु आचाराध्याये यत्र राज्ञः कर्माणि प्रतिपादिता तत्र राज्यं किम इत्यादिकम्। अतः विशालम परिक्षेत्रम जातम धर्मशास्त्र। यदि कश्चित् धर्मशास्त्रे सेना विषये अध्ययनं करोति तर्हि धर्मशास्त्रं किम् इत्यस्य सर्वेक्षणं करणीयं। तदनु लघु करणीयम् अस्ति, यतो हि अस्माभिः स्वकीयः विषयः द्रष्टव्यः वर्तते। अतः विचारितम् एषः विषयस्तु राजधर्मे वर्तते। राजधर्मे किं किम् अस्ति? राज्यस्य वर्णनं वर्तते, सप्तांगस्य राज्यस्य वर्णनं वर्तते। अस्तु तद् ज्ञातं। तर्हि विशालं वाङ्मयं वर्तते धर्मशास्त्रं। धर्मशास्त्रे सेनायाः अथवा राजधर्मे सेनायाः विश्लेषणम् एतत् तु बहु व्यापकं, तद् न कर्तुं शक्यते। अतः शोधः तादृशः स्यात् यः समये कर्तुं शक्यते। अतः विचारितम् एतस्य विषयस्य सप्तांगस्य विश्लेषणं कुत्र कुत्र कृतम्? ये अर्थशास्त्रीयाः विषयाः यत्र सन्ति तत्र कर्तुं शक्यते। अस्तु तर्हि कामन्दकीय नीतिशास्त्रे अथवा कौटिल्य अर्थशास्त्रे अथवा शुक्रनीतिसारे शुक्रनीतादि ग्रंथेषु एते विषयाः वर्णिताः। तर्हि सीमितं परिक्षेत्रं जातं यत् शुक्रनीतिः अथवा कौटिल्य अर्थशास्त्रम् अथवा कामन्दकीय नीतिशास्त्रं द्रष्टव्यं। तदा एवं ज्ञायते यत्र सप्तांगस्य वर्णनं वर्तते, सेनायाः वर्णनं वर्तते, परन्तु कस्मिन् अध्याये कुत्र कियन्तः अध्यायाः सन्ति? एषः साहित्य सर्वेक्षण प्रविधि। तत्र गन्तव्यं, द्रष्टव्यं कस्मिन् कस्मिन् अध्याये एते विषयाः के विषयाः वर्णिताः सन्ति। तदनु यावत् सर्वेक्षणं न क्रियते तावत् समस्याः न आयान्ति, शोध समस्या। अतः शोध समस्या कथं फार्मुलेट करणीयं, तस्य कृते साहित्य सर्वेक्षणं कथं करणीयं? विशालं ज्ञात्वा तत्र अन्तः गत्वा पुनः अन्तः गत्वा स्वकीयं क्षेत्रं निर्धारणीयं, तस्य क्षेत्रस्य अध्ययनं करणीयं, के विषयाः सन्ति। तदनु अध्ययनानन्तरम् एव शोध प्रश्नाः आयान्ति। यदा शोध प्रश्नाः आयान्ति तदा शोध विषयस्य निर्धारणम्। अतः एतद् कर्तुम् एषः विधिः अस्माभिः स्वीकरणीयः। यतो हि प्रत्येकं शास्त्रस्य प्रत्येकं विषयस्य भिन्न भिन्न प्रकारः। अतः सामान्य रूपेण उच्यते यत् सर्वेक्षण विधि शोध विषय निर्धारणाय, शोध समस्यायाः निर्धारणाय सर्वेक्षणं करणीयं, साहित्य सर्वेक्षणं। साहित्य सर्वेक्षण विधि समाश्रयणीयः। तदैव अन्यथा कोऽपि छात्रः कमपि पृच्छति, गुरुजी कः विषयः भवेत्? गुरुजी कथयति श्वः आगच्छतु, अहम् एकं विषयं दास्यामि। सः एकं विषयं ददाति। यदा ददाति सः कथयति मम शोध विषयः निर्धारितः। तेन न सर्वेक्षणं कृतं, न तस्य मनसि शोध समस्या, तत्सर्वं गुरौ अस्ति। गुरोः मनसि समस्या वर्तते, गुरोः मनसि साहित्य सर्वेक्षणं वर्तते, छात्रस्य मनसि किमपि नास्ति। अतः यदि छात्रेण क्रियते तदा
छात्रः जानाति ग्रंथान् उद्घाटयति अहम यदि पृच्छामि यत् कस्मिन् अध्याये कस्मिन् खंडे सेना विषयाः वर्णिताः तत्र के विषयाः वर्णिताः तत्र सेनापतेः नियुक्ति विषयः वर्णितः अथवा तस्य वेतनं वर्णितम् अथवा शस्त्राणि वर्णितानि युद्धनीतिः वर्णिता किं वर्णितम् यावत् ग्रंथावलोकनं न क्रियते तावत् न इदं ज्ञायते यत् अहम् एनं विषयम् अधिकृत्य शोधकर्म कर्तुं प्रभवामि वा न प्रभवामि। अतः अयं सर्वेक्षण विधि प्रत्येकं छात्रैः अनुसरणीयः भवति। यदि न अनुश्रियते तर्हि सम्यक् शोधकार्यं न भवति। शोधकार्यं तु अद्यत्वे सर्वे कुर्वन्ति परन्तु तादृशं शोधकर्म न भवति यदि विधिना न क्रियते। यतोहि बहव्यः पद्धतयः सन्ति। अहं कामपि पद्धतिम् अनुसृत्य करोमि तदा न भवति। नियम विधौ मंत्रैरेव स्मर्तव्यम् इति नियम विध्याश्रयणात् नाना साधन साध्य क्रियायाम् एक साधन प्राप्तौ अप्राप्तस्य अपर साधनस्य बोधको विधि नियम विधि। तो नियम द्वारा यह प्रविधि अस्ति तेनैव विधिना कर्म करणीयम्। यदि अन्येन विधिना क्रियते तदा फलं न लभ्यते। शोध अन्यथा शोध प्रबंधा भिन्ना भिन्ना स्युः। सः अन्येन प्रकारेण लिखितवान् अन्येन प्रकारेण बिब्लियोग्राफी लिखितवान् अन्येन प्रकारेण शोध प्रश्नान् उपस्थापितवान्। एकः प्रकारः शोधस्य अतः शोध प्रबंधस्य एका पद्धति निर्धारिता एतत् पूर्वं तत् पूर्वं पश्चात् एतत्। यदि भिन्नाः पद्धतयः भिन्नैः छात्रैः स्वीक्रियन्ते तर्हि कापि पद्धतिरेव न स्यात्। अतः परीक्षणं कथं भविष्यति। एवं रूपेण यद्यपि बिना पद्धतिमपि केचन सत्यम उद्घाटयन्ति। यथा रामानुजन महोदयाः ये गणित शास्त्रस्य विशेषज्ञाः आसन्। ते कस्यचित् गणित प्रश्नस्य समाधानं लिखन्ति स्म। एतत् समाधानम् अस्ति। कया प्रक्रियया तत् समाधानम् आयाति तद् न लिखन्ति स्म परन्तु तस्य उत्तरं फलं लिखन्ति स्म। ते कथयन्ति भगवती कृपा भवति अहं सर्वं कैलकुलेट करोमि लिखामि। एकः वीडियो मया दृष्टः प्राय सुल्तानपुर नगरस्य एकः छात्रः ग्रामीणः छात्रः। तं यदि पृच्छति भवान् यत् 1915 मध्ये मई मासे 17 दिनांके कः वासरः आसीत् तर्हि कहते अच्छा शुक्रवार तो 3 दिन जोड़ करके बुधवासरः आसीत् स वदति। भवान् यदि समय सारणीं पश्यति तदा ज्ञातुं शक्नोति। दिनचक्रिकां यदि पश्यति यत् तस्मिन् दिनाङ्के स एव वासरः आसीत्। बहवः पृच्छन्ति वीडियो अस्ति। एकः अध्यापकः तं पृष्टवान् भवान् केन विधिना एतद् वदति। स कथयति अहं न जानामि केन विधिना अहं वदामि परन्तु सः वदति। अतः शोधे बिना विधिं यदि भवान् किंचित करोति तदा तद् वैज्ञानिकं न मन्यते तत् विशिष्टं कार्यं न मन्यते तत् अलौकिकम् अस्ति यद् भवान् तथा कर्तुं शक्नोति परन्तु विधेः आश्रयणं करणीयम्। अतः शोध सर्वेक्षणस्य विधि शोध परिकल्पनायाः विधि शोध संरचनायाः विधि एवं रूपेण बहूनां विधीनां विश्लेषणं कृतं। यथा एक्सपेरिमेंटल यदि रिसर्च अस्ति मेथड अस्ति रिसर्च मेथड एक्सपेरिमेंटल रिसर्च मेथड प्रायोगिक यत्र प्रयोगः क्रियते
अस्माकं शोधे प्रयोगः न भवन्ति। यदि आयुर्वेदे वयं शोध कर्म कुर्मः तर्हि लैब अपेक्षितम्। यथा भाषा विज्ञाने लैब भवति ते प्रायोगिकं विश्लेषणं कर्तुं शक्नुवन्ति। अतः एक्सपेरिमेंट यत्र भवति तत्र यह विधि उपयुज्यते एक्सपेरिमेंटल प्रायोगिक विधि कथ्यते। अन्य अन्य विधि सर्वे विधि सर्वेक्षण विधि। मदीया शोध छात्रा उक्तवती यत् सर मम मनसि महती इच्छा बहु कालाद् अस्ति सर्वेक्षणं कर्तुम्। अतः सेना विषये यद् अहं शोध कर्म करिष्यामि तत्र अहं सर्वेक्षणम् अपि कर्तुम् इच्छामि। मया उक्तं सर्वेक्षणं तु अत्र नास्ति, यतोहि एतत्तु टेक्स्ट आधारित ग्रंथाधारित शोध। अस्माभिः कामन्दकीय ग्रंथे कौटिल्य अर्थशास्त्रे एवं तत्र शुक्रनीतौ सेना विषयी ये विषयाः दत्ताः तेषां तुलनात्मकं विश्लेषणात्मकं ऐतिहासिकम् अध्ययनं कर्तुं शक्यते। ऐतिहासिकम् अध्ययनम् अनया दिशा यत् कः पूर्वं कः पश्चात् एवं क्रमेण पूर्वं कः सिद्धान्तः स्वीकृतः पुनः केन वर्धितः कश्च सिद्धान्तः वर्धितः कश्च सिद्धान्तः न्यूनीकृतः इति सर्वं वयं विश्लेषणं कर्तुं शक्नुमः। ग्रन्थाधारितः एव शोधः। अत्र सर्वेक्षणं किम्? सा उक्तवती अहम् इच्छामि। तर्हि मया उक्तं सर्वेक्षणं कर्तुं शक्यते। किं सर्वेक्षणं? यत् आधुनिक काले के डिफेन्स एनालिसिस कानि शोध संस्थानानि सन्ति संपूर्णे विश्वे यत्र डिफेन्स स्टडीज विश्लेषणं भवति। भारते के सन्ति, विश्वे के सन्ति, तेषां किं किं कर्म अस्ति, ते कस्य कोऽपि केवलं शस्त्राणां विश्लेषणं करोति, कोऽपि युद्धनीतेः विश्लेषणं करोति, कोऽपि वेलफेयर विश्लेषणं करोति। यत् सैनिकाः सैन्याधिकारिणाम् अधिकाराः के सन्ति ते अधिकाराः प्राप्ताः भवन्ति। लीगल कार्यं करोति यत् ये सैनिकाः युद्धेषु भागं गृह्णन्ति तत्र बहुविधा विषयाः लीगल विषयाः अपि आयान्ति। अतः तान् विषयान् अधिकृत्य तर्हि संस्थानां शोध संस्थानानां सर्वेक्षणं करोतु। यद् तद्वयं परिशिष्टे दातुम् इच्छामः। सर्वेक्षणं क्रियते। एतस्य सर्वेक्षण विधेः प्रयोगः सोशल साइंस मध्ये भवति। यथा पॉलिटिकल साइंस मध्ये, सोशियोलॉजी मध्ये, अर्थशास्त्रे सर्वेक्षणं क्रियते। सर्वेक्षणं कृत्वा एव जानन्ति कियन्तः आर्थिक रूपेण उत्कृष्टाः कियन्तः आर्थिक रूपेण न्यूनाः सन्ति। तर्हि सर्वेक्षण प्रविधि सोशल साइंस मध्ये भवितुम् अर्हति, अस्माकम् अपि भवितुम् अर्हति भाषा विज्ञाने। अथवा अहं सर्वेक्षणं करोमि यत् अस्माकं ज्ञान परम्परायाः कियान् प्रभावः अद्यापि अस्ति। अतः अहं ग्रामे गत्वा एकस्मिन् ग्रामे गच्छामि, तस्मिन् ग्रामे गच्छामि यस्मिन् ग्रामे कुमारिल भट्टस्य जन्म अभूत्। अहं तस्मिन् ग्रामे गत्वा 20 जनान् पृच्छामि यत् भवान् कुमारिल भट्टं जानाति। अहं 20 जनान् पृच्छामि, तत्र 18 जनाः कथयन्ति आम् अहं जानामि। ते जनाः कृषकाः सन्ति, न कदापि विश्वविद्यालयं गतवन्तः। तेन कः सिद्धान्तः प्रवर्तितः? यदि केचित् कथायाम् आख्याने किंचित वर्णयन्ति तदा अहम नॉलेज मैपिंग यत् ज्ञान परंपरा अद्यापि जीवति इति सर्वेक्षण द्वारा प्रतिपादयितुं शक्नोमि। परन्तु एतान् विषयान् अधिकृत्य संस्कृत क्षेत्रे कार्यं न भवति। इतिहास जनाः, सोशल साइंस जनाः अस्माकम् अपि विषयान् गृहीत्वा नॉलेज मैपिंग कुर्वन्ति यत् वर्तमान कालीनेपि समाजे ज्ञानं वर्तते यत् ज्ञानं प्राचीन काले प्रतिपादितम्।
एवं रूपेण सर्वेक्षण विधि एक शोधस्य प्रविधि तस्य प्रयोगः अस्माभिः स्व शोधस्य विश्लेषण काले एतस्य विधेः उपयोगः क्रियते। क्वेश्चनर निर्माण प्रश्न निर्माणं क्रियते यत् बहवः प्रश्नाः सोशल साइंस मध्ये एतस्यापि प्रश्न विधेः यत् प्रश्नाः क्रियन्ते बहवः 20-50 शतं प्रश्नाः क्रियन्ते एवं विभिन्न क्षेत्रेषु गत्वा तस्य प्रश्नानाम् अध्यापकानां यथा राष्ट्रीय शिक्षा नीतिः निर्मिता एतस्याः नीतेः विषये भवतः किं मतम्? अहम् एकं सर्वेक्षणं जनानां एजुकेशन मध्ये अहम् अध्यापकः अथवा अहं छात्रः अहम् एतदिच्छामि अहम् एकं प्रोजेक्ट गृहीतवान् अथवा शोधं करोमि यत् अध्यापकेषु विश्वविद्यालयेषु ते छात्राः आचार्याः मन्यन्ते न वा अयम् इयं नीतिः शोभना वा न शोभना। अतः शिक्षा नीतिम् आश्रित्य मया शतं प्रश्नाः निर्मिताः। प्रश्नानां निर्माणस्यापि विधि वर्तते यत् केन प्रकारेण क्वेश्चन फार्मुलेट करणीयम्। अतः तं विधिम् अधिकृत्य अहं प्रश्नावली निर्माणं कृतवान् गत्वा पृष्टवान्। एतस्य प्रयोगः अस्माकं शोधे संस्कृतेऽपि कर्तुं शक्यते। अद्यत्वे न्यूनाः केचित् कुर्वन्ति परन्तु विभिन्न क्षेत्रेषु केचन मया शोध प्रबन्धाः दृष्टाः यत् प्रश्नोत्तर विधिरपि तत्र स्वीकृतः। एवं इंटरव्यूज जनानां साक्षात्कार तर्हि मयापि यतोहि मम छात्रायाः हार्दिकी इच्छा यत् मम शोधे सर्वेक्षणमपि भवतु इंटरव्यू अपि भवतु। यद्यपि तस्याः इंटरव्यू इत्यस्य कृते मतं नासीत् यद्यपि सर्वेक्षणं भवतु परन्तु मया उक्तम् इंटरव्यू अपि करोतु। केषाम् इंटरव्यू? ये डिफेंस एनालिसिस एक्सपर्ट सन्ति तान् पृच्छतु। एतान् ग्रन्थान् आश्रित्य प्रश्न निर्माणं करोतु। यतोहि अस्माकं हाइपोथिसिस एवं अस्ति यत् डिफेंस स्टडीज मध्ये एतेषां सिद्धान्तानाम् अद्यापि उपयोगः कर्तुं शक्यते। अद्यापि सेना संबंधी चिन्तने एतेषां महत्वपूर्णा भूमिका भवितुम् अर्हति इति हाइपोथिसिस अस्ति। तस्याः प्राक्कल्पनायाः सिद्धिः शोधद्वारा करिष्यते। उदाहरणानि काञ्चित् पूर्वं प्रदर्शयिष्यन्ते। एतस्मिन् विषये एव ये डिफेंस स्टडीज एक्सपर्ट सन्ति तान् यदि पृच्छति कश्चित् किं भवान् चिन्तयति युद्धनीति निर्माणे कौटिल्यस्य योगदानम् अद्य भवितुम् अर्हति? यदि भवितुम् अर्हति तर्हि भवान् किं चिन्तयति केन प्रकारेण भवितुम्? एषः प्रथमः प्रश्नः। यदि उत्तरं सः ददाति भवान् तानि उत्तराणि लिखति और विविधानि उत्तराणि तस्य भविष्यन्ति। यतोहि विभिन्नाः आचार्याः विशेषज्ञाः भविष्यन्ति। अतः तेषाम् उत्तराणां संकलनेन विश्लेषणेन भवान् स्वशोध प्रबन्धं रचयितुं शक्नोति। एतद् भवति इंटरव्यू पद्धति, साक्षात्कार विधि। तदनु केस स्टडीज। केस स्टडी किं भवति? केस स्टडी भवति यथा साइंस मध्ये चिकित्सा क्षेत्रे केस स्टडी कथं क्रियते? एकः बीपी पेशेंट आगतः। बीपी पेशेंट कृते औषधं प्रदत्तम्। यदा औषधं प्रदत्तम् एकम् एव औषधम् एकस्मिन् दिने 100 बीपी रोगीभ्यः प्रदत्तं यत् औषधं। परन्तु 5 दिनानन्तरम् एकः आगत्य कथयति अनेन
मम शिरसि वेदना जायते, एकः कथयति बहु निद्रा आयाति, एकः आगत्य कथयति मम तु सम्यक् अस्ति, किञ्चिदपि अधुना तु अहं बहु शान्तिम् अनुभवामि, मम काचित् समस्या नास्ति। तर्हि चिकित्सकः किं करोति? परिवर्तनं करोति, औषध परिवर्तनं। यस्य शिरसि वेदना जायते, यस्य अधिक निद्रा आयाति, तस्य औषध परिवर्तनं करोति एवं टेस्ट लिखति, किंचित टेस्ट। तद्वारा बहूनां रोगिणां कृते एकमेव औषधं ददाति, पुनः पश्यति कस्य का समस्या जायते, पुनः तस्य परीक्षणं करोति, केन कारणेन अस्य समस्या जायते, एवं रूपेण बहूनां जनानाम् उपरि एकस्य औषधस्य प्रयोगद्वारा निर्धारितं करोति यत् यदि एवं भवति तदा एतद् औषधं दातव्यम्, एतत् मात्रायां दातव्यम्, एवं रूपेण रोगस्य वा रोगिणां केस स्टडी कृत्वा चिकित्सकाः विशेषज्ञाः भवन्ति एवं स्वकीयं शोधपत्रं प्रस्तुवन्ति। अस्माभिः केस स्टडी कथं क्रियते? यथा धर्मशास्त्रे विवाहस्य नियमः प्रदत्तः, कन्या स्त्रीधनस्य विश्लेषणं कृतं, दायभागे बहवः नियमाः प्रदत्ताः, बहवः विवाह नियमाः प्रदत्ताः। अद्यत्वे यः हिन्दूला वर्तते स मिताक्षरा दायभागम् अधिकृत्यैव प्रवर्तते। अतः ग्रन्थे नियमः, हिन्दूला मध्ये नियमः एकः, अस्माकं शास्त्रे यह नियमः तस्यैव नियमस्य आधुनिक भाषायां विश्लेषणं। यदा समस्या जायते तदा न्यायालये गच्छति। यदि भवान् विवाहम् अधिकृत्य संपूर्ण भारते उच्च न्यायालये अथवा सर्वोच्च न्यायालये ये निर्णयाः विवाह विषये, हिंदू मैरेज एक्ट इत्यस्य उपरि ये निर्णयाः दत्ता, सर्वेषां निर्णयानां विश्लेषणं कृत्वा निर्धार्यते यत् के नियमाः परिवर्धिताः, के परिवर्तिताः, कश्च व्याख्यान विधि तैः स्वीकृतः न्यायाधीशैः। एवं रूपेण केस स्टडी, ला छात्राः केस स्टडी कुर्वन्ति। वयं विदेश नीति क्षेत्रे यदि कश्चित् एकः विशेषज्ञः विदेश नीति एकस्य देशस्य केस स्टडी करोति, अतः एरिया स्टडीज, केस स्टडीज इत्यादयः विषयाः, एषः अपि एकः विधि शोधस्य केस स्टडीज। एवं रूपेण ऑब्जर्वेशनल ट्रायल्स क्रियते, परीक्षणं क्रियते, ऑब्जर्वेशनल ट्रायल्स क्रियते, यथा औषधीनां ट्रायल क्रियते। एवं दृश्यते यत् किं परिवर्तनं भवति कृषि क्षेत्रे, जीव विज्ञान क्षेत्रे, साइंस क्षेत्रे एतत् क्रियते। अस्माकं ह्यूमैनिटीज अथवा सोशल साइंस मध्ये प्रायः अस्य विधेः उपयोगः न क्रियते। एवं रूपेण भिन्न भिन्न प्रविधीनां वयं प्रयोगं कुर्मः। अस्माकं प्रयोगस्तु अस्माकं शास्त्रे ये विधयः सन्ति तेषां यदा वयं शोधे उपयोगं कुर्मः, यथा सोशियोलॉजिकल रिसर्च वर्तते, धर्मशास्त्रम् अधिकृत्य एकं यदा अहं करोमि अथर्ववेदे धर्मशास्त्रीय विषयाणां समाजशास्त्रीयम् अध्ययनं, यतोहि लोकस्य बहवः विषयाः तत्र विवेचिताः। तो सोशियोलॉजिकल एनालिसिस, एम्पिरिकल रिसर्च अर्थात प्रायोगिक शोध। तो प्रायोगिक शोधाः यथा अनुप्रयोग दिशा वयमपि कर्तुं शक्नुमः, परन्तु यथा ते प्रयोगं कुर्वन्ति, एप्लिकेशन साइंस क्षेत्रे कुर्वन्ति, तथा वयं न कुर्मः, न कर्तुं शक्नुमः। यतोहि अस्माकं सर्वोऽपि शोधः मूलतः ग्रन्थाधारितः। ग्रन्थेषु सिद्धान्ताः सन्ति, तेषां सिद्धान्तानां वयम् आविष्करणं कुर्मः कदाचित्
स्पष्टीकरणं कुर्मः, कदाचित् वयं शोधनं कुर्मः, शुद्धिं कुर्मः, परिष्कृतिं कुर्मः, एवं रूपेण वयं नूतनं किंचित कुर्मः। अथ फील्ड स्टडी, क्षेत्रे गत्वा वयं कर्म कुर्मः। यथा अस्माकं फील्ड स्टडीज किमस्ति, वयमपि फील्ड वर्क इत्यत्र गच्छामः। सोशल साइंस मध्ये फील्ड वर्क इत्यत्र गच्छन्ति, तो वयमपि अस्माकं विश्वविद्यालये फील्ड वर्क कृते विश्वविद्यालयेन ये छात्राः सन्ति धनं प्रदीयते, फील्ड वर्क कृत्वा आगच्छति। 1 लक्ष रूप्यकाणि प्रतिवत्सरं भवन्ति छात्राणां कृते फील्ड वर्क। तर्हि फील्ड वर्क किं करणीयं, तदा छात्रान् वयं प्रेषयामः पाण्डुलिपि पुस्तकालयेषु यत् ते गत्वा जानन्तु कथं सर्वेक्षणं करणीयं, कथं पाण्डुलिपि प्राप्ति कथं भवति, केन रूपेण भवति, केन रूपेण तत्र संशोधनं क्रियते, लिपि ज्ञानम् इत्यादिकं वर्कशॉप मध्ये वयं एतदेव फील्ड वर्क। परन्तु सोशल साइंस मध्ये फील्ड वर्क भिन्नं वर्तते। अतः फील्ड वर्क कृत्वा, प्रोजेक्ट निर्माणं कृत्वा, फील्ड वर्क कृत्वा स्वकीयस्य शोध विषयस्य निर्धारणं क्रियते। अयम् एकः विधि, प्रोजेक्ट विधि, येन विधिना वयं शोध विषयस्य निर्धारणं कुर्मः। अतः एतदपि फील्ड वर्क विधि अपि क्षेत्र भ्रमण विधि अपि अस्माभिः स्वीक्रियते। क्रिटिकल मेथड एतदेव वस्तुतः अस्माभिः क्रियते। आलोचनात्मकम् अध्ययनं क्रिटिकल, तो क्रिटिकल मेथड किं क्रियते, यदि पाठः नूतनतया एकः पाण्डुलिपि ग्रन्थः स्वीकृतः तस्य अध्ययनं क्रियते, तदा क्रिटिकल एनालिसिस, क्रिटिकल एडिशन, क्रिटिकल समीक्षात्मक पाठ, एडिशन विभिन्नं भवति। एकम एडिशन एकस्य ग्रन्थस्य यदि प्रकाशनं क्रियते, कमपि ग्रन्थं दृष्ट्वा, एकां पाण्डुलिपिं दृष्ट्वा यदि भवान् ग्रन्थस्य सम्पादनं करोति, तत्तु एडिशन भवति, एकं संस्करणं भवति। परन्तु यदि एकस्मिन् विषये एकं ग्रन्थम् अधिकृत्य बहूनां पाण्डुलिपीनां पाठान् गृहीत्वा एकस्य शुद्धस्य पाठस्य निर्धारणं करोति, तदा क्रिटिकल एडिशन भवति, आलोचनात्मकं संस्करणं भवति। आलोचनात्मक संस्करण निर्माणस्य एकः विधि। एकेन विदुषा उक्तं मया अस्य नाटकस्य मया क्रिटिकल एडिशन निर्धारितम्, अनेन अहं साधयितुं शक्नोमि इदम् एव नाटकं वस्तुतः कविना लिखितमासीत्। मया उक्तं भवान् यदि कथयति एतदेव कविना लिखितमासीत्, तदा एतद् सर्वथा साधयितुं न शक्यते। किमर्थम्? अद्यत्वेपि यदि अहं कथयामि एकम् आचार्यं भवान् अभिज्ञान शाकुन्तलस्य प्रयोगं करोतु, यथा अभिज्ञान शाकुन्तलम् अस्ति तथा अभिज्ञान शाकुन्तलस्य प्रयोगः न भवितुं शक्यते। डायरेक्टर एकं कापि निर्माणं करोति, यः डायरेक्ट करोति निर्देशकः, सः एकां भिन्नां प्रतिं निर्माति, तत्र बहूनि वाक्यानि लिखति। यथा सूत्रधारः प्रविशति, ततः पूर्वं सूत्रधार पर्यन्तं तु निर्देशकस्य वर्तते। एतद् वयं मृच्छकटिके द्रष्टुं शक्नुमः। तत्र उक्तं यत् शूद्रकस्य नाम वर्तते, शूद्रकस्य अवस्था वर्तते,
शूद्रकोऽग्निं प्रविष्टः अतः कथं रचयितुं शक्नोति शूद्रकः तत्र ग्रंथे अस्ति अतः एतेन निर्धार्यते यत् शूद्रकः अस्य रचयिता नास्ति अस्य रचयिता अन्यः अन्यथा शूद्रकः कथं एतद् रचयितुं शक्नोति। मया उक्तम् एषः निर्देशक पाठः येन निर्देशकेन एतस्य मंचनं कृतम् एतावत् पर्यन्तं पाठः वर्तते सः पाठः निर्देशकेन रचितः अद्यापि तथा क्रियते। अद्यापि यह फिल्म राइटर भवति एवं फिल्म निर्देशकः यह भवति यह स्क्रिप्ट राइटर भवति सर्वे भिन्ना भवन्ति यदा प्रयोगं कुर्वन्ति तर्हि बहु किंचित परिवर्तन एकस्यैव नाटकस्य बहुभिः यदि मंचनं क्रियते बहुभिः निर्देशकैः मंचनं क्रियते भिन्नाः भिन्नाः पाठाः भवन्ति। अतः भिन्नान् पाठान् अधिकृत्य निर्देशक पाठान् अधिकृत्य यदि कश्चित् कथयति यत् अहं कवेः शुद्धं पाठं प्रदर्शयामि इति प्रमाणैः प्रमाणितं कर्तुं न शक्यते। एवं रूपेण क्रिटिकल एडिशन इत्यस्य यह पद्धति या पद्धति वर्तते सा वैदेशिकी पद्धति। अनया पद्धत्या तर्हि बहूनां श्लोकानां बहिष्करणं क्रियते। महाभारतस्य क्रिटिकल एडिशन निर्मितं बहवः श्लोकाः निस्सारिताः पश्चात् तेषां श्लोकानाम् उपरि प्राचीना टीका उपलब्धा। अधुना तु न किमपि कर्तुं शक्यते यतोहि एडिशन आगतम्। अतः नूतनस्य एडिशन संस्करणस्य क्रिटिकल संस्करणस्य आवश्यकता वर्तते। अतः एतत्र अस्माभिः परीक्षणं करणीयं। यत्र ग्रन्थाः मुखस्थाः सन्ति तस्मिन् केन प्रकारेण पाठ निर्धारण एषा वैदेशिकी पद्धति। वैदेशिकाः ग्रन्थस्य उपरि क्वेश्चन कुर्वन्ति। मम तु अयम् आग्रहः कस्यापि ग्रन्थस्य ये केपि पाठाः यत्र कुत्र उपलब्धाः स्युः ते सर्वेपि सम्बलिताः एकत्र भवन्तु। सम्बलितः एकः ग्रन्थः संपादनीयः न कोऽपि पाठः इतस्ततः करणीयः। ये केऽपि पाठाः सन्ति ते सर्वेपि स्वीकरणीयाः। अद्यत्वे केचित् कथयन्ति एषः श्लोकः युगानुकूलः नास्ति अतः निस्सारणीयः। तर्हि एवं यग्रे युगे युगे आगमिष्यन्ति। यदि एकस्मिन् काले आगत्य 5 श्लोकान् निस्सारयिष्यन्ति अन्यस्मिन् काले अन्यः 5 एवं तु ग्रन्थः एव समाप्तः भविष्यति। एषापि पद्धति न शोभना। यदि एषः श्लोकः अद्य युगान् तर्हि अस्माकं किम्? वयं तु तस्य श्लोकस्य न व्याख्यातारः न रचयितारः न अस्माकं सहमति तत्र आवश्यकी। तेन विरचितं सः जानातु। मया तु तस्य पाठः प्रदत्तः। अतः बहवः जनाः पुराण विषये काव्यादि विषये धर्मशास्त्रादि विषये बहूनि मतानि उपस्थापयन्ति। परन्तु एतद् विषये अद्यत्वे तु इयमेव पद्धति वर्तते क्रिटिकल एडिशन निर्माणाय। बहुसंख्या यत्र जनमतं वर्तते 5 पाण्डुलिपयः यत् कथयन्ति और एकाकिनी एका पाण्डुलिपि सा वदति तस्याः मतं न स्वीकरणीयं। 5 पाण्डुलिपीनां बहुमतं वर्तते तदेव मतं स्वीकार्यम्। अतः एतस्मिन् विषये अस्माभिः समीक्षा कार्या। परन्तु एतद् क्रिटिकल मेथड वर्तते। अन्यच्च आलोचनात्मक पद्धति वर्तते। आलोचना शास्त्रम यथा साहित्ये आलोचना क्रियते तथैव कस्यचित् क्रिटिकल एनालिसिस ऑफ संकर्षण कांड। तो क्रिटिकल एनालिसिस अर्थात गुण दोषात्मकं सर्वं विश्लेषणं क्रियते। एवमेव प्रॉब्लम बेस्ड मेथड। काचित् समस्या वर्तते तां समस्याम् अधिकृत्य मेथोडोलॉजी निर्माणं करणीयम्। एक सर्वेषु शोधेषु समाना समस्या नास्ति। अतः समस्या बेस्ड मेथोडोलॉजी। अतः या अस्माकं शोध समस्या वर्तते अस्माकं तु
प्रायः ग्रंथाधारिता समस्या, अतः तथा नास्ति अन्येषु क्षेत्रेषु अस्य उपयोग सर्वे बेस्ड मेथड यथा उक्तम। तो सर्वे बेस्ड मेथोडोलॉजी शोध प्रबंध लेखनस्य कंपैरेटिव मेथोडोलॉजी तुलनात्मकम् अध्ययनं क्रियते। अतः अद्यत्वे एतस्य तुलनात्मकम् अध्ययनस्य प्राधान्यं दृश्यते, यतोहि मल्टी डिसिप्लिनरी रिसर्च भवतु इति बहूनां मतम् आयाति। वयं यद्यपि तत्र भर्तृहरिणा अपि उक्तं, कुमारिल भट्टेन अपि उक्तं, यदि कश्चित् एकम् एव मतं जानाति तर्हि किं जानाति। तेन स्वकीयं मतं तु ज्ञातव्यम्, अन्येषाम् अपि मतं ज्ञातव्यम्। यदि मतं न ज्ञायते तर्हि स्वकीयस्यापि मतस्य सम्यक् प्रस्तुतिः न भवति, एवं विभिन्न मतानां ज्ञानम् आवश्यकम्। अतः स्नातकानां इयं भूमिका भवति समाजे, यत् सर्वाः सूचनाः आकलय्य ते किञ्चित् कथयेयुः। कुमारिल भट्टेन उक्तं, मीमांसाख्यातु विद्येयं बहुविद्यान्तराश्रिता। व्याकरणं कुत्र नास्ति, साहित्यं कुत्र नास्ति, छन्दशास्त्रं कुत्र नास्ति, अतः लॉजिक कुत्र नास्ति, सर्वत्र अपेक्षितम्। अतः यदा अद्यत्वे मल्टी डिसिप्लिनरी एवं वाक् तत्वस्य व्याकरण दिशा, कश्मीर शैव दिशा एवं शैवागम दिशा विश्लेषण, अत्र अधुना अद्यत्वे समस्या जायते। यदा PhD शोध प्रबंधः आगतः, उपाधि अपि लब्धः, यदि शोध छात्रः अध्यापनस्य कृते एप्लिकेशन करोति, व्याकरण विभागे करोति, तदा कथयति सर्वे अध्यापकाः कथयन्ति अयं व्याकरण विशेषज्ञः अथवा शैवागमे विशेषज्ञः अथवा कश्मीर शैवे विशेषज्ञः। विशेषज्ञता निर्धारणे महती समस्या जायते। अतः यथा पूर्व काले एकः चिकित्सकः भवति स्म, संपूर्णस्य शरीरस्य चिकित्सां करोति स्म। यद्यपि अष्टांग आयुर्वेदः, आयुर्वेदम अष्टांगम वर्तते, अष्टौ अंगानि सन्ति, तथापि एकः आयुर्वेद चिकित्सकः सर्वं करोति स्म। परन्तु अद्यत्वे नाक कान गला इत्यस्य एकः, तत्र शीर्षः भिन्नः, अन्यस्य भिन्नः, चेस्ट इत्यत्र सर्व शरीराणां भिन्नाः भिन्नाः माइन्यूट विशेषज्ञाः सञ्जाताः। एकस्य क्षेत्रस्य विशेषज्ञाः भवन्ति। अतः विशेषज्ञता यदि बहु विषयिका भवति तर्हि सम्यक् अद्यत्वे न स्वीक्रियते। एकस्मिन् भवान् बहून् विषयान् जानातु, परन्तु एकस्मिन् विषये विशेषज्ञता भवतु। परन्तु अद्यत्वे मल्टी डिसिप्लिनरी एतदर्थम् उच्यते, यतोहि यदि भवान् एकस्मिन् विषये एव विशेषज्ञः, तदा सेवा कार्यं यदि न लभ्यते तर्हि अन्यं विषयं न जानाति। अतः सेवा न लभ्यते तर्हि बहून् विषयान् जानातु। इयं या शिक्षा नीतिः आगता, तत्र माइनर मेजर एंड माइनर सब्जेक्ट कृते एकस्मिन् विषये मेजर करोतु, अस्मिन् अन्यस्मिन् विषये माइनर विषये विभिन्न विषयान् ग्रहीतुं शक्नोति। येन बहुविधाः विषयाः छात्रैः अवगताः स्युः, येन रोजगार कृते वृत्ति कृते काचित् समस्या न भवतु। कंपैरेटिव स्टडी एते तो विश्लेषणात्मकम् अध्ययनं क्रियते, विवेचनात्मक अध्ययनं क्रियते, प्रयोगात्मक एप्लीकेशन क्रियते, सर्वेक्षणात्मकम्, आलोचनात्मक, तुलनात्मकम्। एतेषां विधीनां वयं प्रयोगं कुत्र कुर्मः? शोध प्रबंध लेखने, शोध प्रश्न निर्माणे भिन्नः, सर्वेक्षणे भिन्नः, शोध प्रस्ताव निर्माणे भिन्नः, हाइपोथेसिस निर्माणे भिन्नः विधि एवं विभिन्नाः प्रविधयः तत्र शोधे स्वीक्रियन्ते। केवलं लेखनाय, पाठस्य शोध अध्यायानां लेखनाय विश्लेषणात्मक, विवेचनात्मकं,
प्रयोगात्मकम, सर्वेक्षणात्मकम, तुलनात्मकम, आलोचनात्मकम एवं प्रभेदम स्वीकृत्य वयम शोध यथा विषयः वर्तते तथा वयम एतान विधीन स्वीकृत्य स्वकीयं शोध प्रबंधम रचयामः। अतः विधेः सम्यक रूपेण यदि ज्ञानं भवति तदा यथा शोध पत्र निर्माणं ये शोधं कर्तुं गच्छन्ति, अद्यत्वे निश्चितं ये शोधार्थिनः सन्ति ते नूनमेव पत्रद्वयं प्रस्तुतवन्तः स्युः, पत्रद्वयं तेषां प्रकाशितं स्यात्, स्वकीये विषये कमपि सम्मेलने भागं गृहीतवन्तः स्युः, एवं रूपेण यूजीसी कथित। परंतु अस्माभिस्तु पूर्वतः एव इदं करणीयम्। यदि स्वकीय शोध विषये शोध पत्र लेखनस्य पूर्वमेव अभ्यासः क्रियते तर्हि विशिष्टः शोध प्रबन्धः भवति। अद्यत्वे शोधाध्यायाः भवन्ति, एक प्रथमस्य अध्यायस्य द्वितीयाध्यायेन कोऽपि सम्बन्धः एव न भवति, एवं लेखः एव न भवति यत्र लेखन किञ्चित् तत्र संयुक्तता स्यात्, संयुक्तता एव नास्ति। एकं पैरा अन्यदस्ति, द्वितीयं पैरा अन्यदस्ति, क्रमः एव नास्ति। अतः यदि एतस्य अभ्यासः पूर्वमेव शोधलेखस्य प्रविधेः प्रयोगः प्रागेव क्रियते तदा अस्माकं वैशिष्ट्यं जायते। और बिना प्रविधिं यदि वयं लेखं लिखामः, शोधं कुर्मः तर्हि कार्यं तु भवति, अपूर्वता न जायते, फलं न उत्पद्यते। अतः सम्यक फल प्राप्तये अस्माभिः शोधानुरूपं विधिम अनुसृत्य एव कर्म करणीयम्। एतस्य विधेः सर्वेषां विधेः ज्ञानम् आवश्यकम् इति कृत्वा अस्माभिः अद्यत्वे ग्रंथोपि नास्ति तर्हि ऑनलाइन बहु सामग्री वर्तते। यदि भवान् सर्वेक्षणस्य नियमान् ज्ञातुम् इच्छति, आलोचनात्मकं कथं भवति एतत् सर्वं ज्ञातुम् इच्छति तर्हि कंप्यूटर द्वारा एतत् सर्वं ज्ञातुं शक्यते। ऑनलाइन बहु मटीरियल वर्तते। अतः सर्वेषां ज्ञानम् अस्माभिः करणीयम्। यतोहि नियम विद्या नियमानुसारमेव अस्माभिः कार्यं करणीयम्। यदि नियमस्य उल्लङ्घनं क्रियते तर्हि सम्यक् शोध प्रबन्धः न भवति इत्येव उक्त्वा अहं विरमामि। अधिकः कालः सञ्जातः। सर्वेभ्यो नमस्कारान् समर्प्य मुख्य रूपेण अस्माकं त्रिपाठीवर्येभ्यः प्रणामान् आविष्कृत्य अत्रैव अहं विरमामि। नमो नमः, धन्यवादः। प्रणमामि आचार्यान्। अधुना अत्र यदि केषाञ्चित् अत्र जिज्ञासाः वर्तन्ते तर्हि ते सर्वे अपि स्वकीयान् हस्तान् उत्तोलयन्तु। अत्र सर्वप्रथमः अस्माकं मध्ये अस्ति गोविन्दजी मिश्रः। तान् अहम् अनुरुन्धे कृपया स्वकीयां जिज्ञासां। जी धन्यवादः। गुरून् प्रणमामि। अत्र गुरवः प्राक्कल्पना निर्माणे केन विधिना प्राक्कल्पना निर्माणं करणीयम् इति? प्राक्कल्पना भवति हाइपोथेसिस। हाइपोथेसिस अर्थात भवतः शोधस्य किं फलं भविष्यति। भवान् यं शोधं कर्तुं गच्छति तस्य शोधस्य किं फलं भवान् इच्छति। भवतः दृशा अस्य फलं किमस्ति। यदि मन्यताम् एकः छात्रः अर्थशास्त्रे वा काव्यशास्त्रे अनुसंधानं करोति, एकं वाक्यं लिखति यत् आज के साहित्यिक चिंतन में इसका उपयोग किया जा सकता है, इन विधानों का भी उपयोग किया जा सकता है और ये उपयोगी है। क्योंकि सबसे बड़ा ऑब्जेक्शन लगता है कि ये सब आउटडेटेड चीजें हैं, हमारी परंपरा की चीज जो हैं अब ये पुराने हो गए। एक व्याख्यान हम कर रहे थे कहीं और कोई बड़ी अधिकारी थे, तो उन्होंने अपने व्याख्यान में कहा कि
अब हम ऐसा थोड़ी है कि हम बैलगाड़ी युग में जाएंगे, आज जमाना बदल गया। तो हम अपने व्याख्यान में कहे कि हम जब अब पुरानी चीज कहते हैं तो हम बैलगाड़ी युग में थोड़ी चले जाते हैं। हम पुरानी चीज का, हर विषय का हर काल में महत्व होता है, सार्वभौमिक विषयों का महत्व होता है। वो हम काल में नहीं जानते जाते हैं, हम उन विषयों का, उन ज्ञान का, उस सिद्धांत का आज के युग में हम उपयोग करें, ये हमारा मत होता है। तो इसी तरह से हम ये सिद्ध करना चाहते हैं कि आज उपयोगी है। तो पूरे रिसर्च का ये उद्देश्य बना देते हैं कि जो हम शोध कर रहे हैं यह आज के ज्ञान के लिए उपयोगी है, यही सिद्ध करना उसकी हाइपोथेसिस हो गई। तो एक हाइपोथेसिस एक छात्र के दृष्टि से, लेकिन हो सकता है उसने वो कोई किसी नए ज्ञान का, जब दूसरा कोई देखे कहा अरे ये तो अद्भुत निकल गया इसमें। तो हम छात्र जब जाते हैं शोध करने, तो शोध से हम पूछते हैं कि भाई आप इस शोध काम को करेंगे तो क्या फल होगा, क्या इसका रिजल्ट होगा। तो हम कहें इसका कुछ भी रिजल्ट नहीं होगा गुरुजी। तब कैसे होगा, तब तो व्यर्थ हो जाएगा शोध। तो हाइपोथेसिस एक बनानी पड़ती है। अब ये कैसे बनेगी हाइपोथेसिस, तो बिना पढ़े हाइपोथेसिस बन नहीं सकती। तो क्या करना है, सर्वेक्षण करना है। अब हमें सिनॉप्सिस 15 दिन में सबमिट करनी है। तो सर्वेक्षण क्या हम पूरा जिस तरह से 5-8 ग्रंथ पढ़ते हैं उसे पढ़ पाएंगे, तो नहीं पढ़ पाएंगे। तो उसके लिए 15 दिन में किस प्रकार से हम अध्ययन करें, इतिहास का अध्ययन करें, सिद्धांतों का अध्ययन करें, उसके पारिभाषिक शब्दों का अध्ययन करें, उसके अन्य विद्वानों के ग्रंथ सेकेंडरी किताबों का अध्ययन करें कि किसने क्या इसके अच्छाई बताई है, क्या इसका इस शास्त्र का दोष बताया है, उस तरीके से पूरा सर्वेक्षण करके तैयार करें, लिस्ट बनाएं, 10 तरह की प्रश्न और समस्या प्राकल्पना बनाएं। फिर अपने गुरुजी के पास जाएं, कहें कि सर ये हमने बनाया। तो गुरुजी ने कहा सबको पहले तुम बताओ किस दृष्टि से सोचे थे। उन्होंने बताया, विश्लेषण किया, तो गुरुजी ने कहा ये तो ठीक नहीं, ये वाला ठीक। इस प्रक्रिया से हम अपनी प्राक कल्पना, अपने शोध विषय, अपने शोध प्रश्न को निर्धारित करते हैं। विधि। जी धन्यवाद। चंदन पाठक जी नमो प्रश्नं नमः। कर्तुम् इच्छन्ति। नमो नमः। एकः मम ध्वनिः श्रूयते खलु? आम् आम् श्रूयते। आम्। एकः विषयः वर्तते, अर्थात् इदानीं भवद्भिः यत् प्रतिपादितं केस् स्टडी। तर्हि किं केस् स्टडी इति विषयः थ्योरेटिकल् रिसर्च् मध्ये कर्तुं शक्यते वा? आम्। अर्थात् भवद्भिः यथा प्रतिपादितं केवलं चिकित्साशास्त्रे एवं कर्तुं शक्यते। विधि भवान् कस्मिन् शास्त्रे कर्तुम् इच्छति? यदि व्याकरणे इति कर्तव्यं चेत् कथं केस् स्टडी भवेत्? हाँ, केस स्टडी व्याकरणे यदि केस अर्थात एक विषय स्वीकरणीय, एकम विषयम् अधिकृत्य धात्वर्थः, धात्वर्थ केस वर्तते। धात्वर्थ विषये के आचार्याः व्याकरणे न्याये मीमांसायां व्याकरणेऽपि विभिन्नाः आचार्याः कालक्रमेण विषयान् उपस्थापितवन्तः, तेषां कालक्रमानुसारं परिवर्तनं परिवर्धनं प्रदर्शयता। यदि भवान् सर्वेषां विश्लेषणं करोति केस स्टडी भविष्यति। केस कः अस्ति? धात्वर्थ। तस्य कालक्रमे ऐतिहासिक क्रमे यदि एक अर्थ था तो दो अर्थ कब माना गया, क्यों माना गया, किसने पहली बार इसको स्वीकार किया, किस ग्रंथ में ये पहली बार आया। इस तरह से हम एक को बना करके कर ले। आजकल किस स्टडी का महत्व है तत्र न्याय शास्त्रे यतो हि ते गच्छन्ति वाक्कीलाः तदा तत्कालमेव बहूनां विषयाणां तेषां ज्ञानम् आवश्यकं भवति न्यायालये। यत्
एषः निर्णयः तत्र वर्तते, एषः निर्णयः तत्र वर्तते, एषः ते उद्धरन्ति। धर्मशास्त्रे इदम् उच्यते प्राङ्न्याय, एतद् उत्तरे उच्यते सम्प्रतिपत्तिः, मिथ्या, पूर्वन्यायः, अप्रत्यवस्कन्ननम् इति चतुर्विधं तत्र उत्तरं शास्त्रकारैः दत्तं। पूर्वन्याय अयमेव, अयम् अन्यस्मिन् विवादे अयं पराजितः, अतः एनम् आरोपं ममोपरि करोति। एवं प्राङ्न्यायस्य परिकल्पना तत्रापि आसीत्। अद्यत्वे विशेष रूपेण अथवा रोग विषय केस स्टडी भवति, अथवा देखिए अब पानी, किसी क्षेत्र का जल खराब हो गया गांव का, तो हम उसका केस लेते हैं कि क्यों खराब हुआ, कब से खराब हुआ, किस स्तर तक जल खराब है, कौन कौन रोग से ग्रसित है। तो हम पूरा प्रोजेक्ट करते हैं, एक डाटा बनाते हैं और रिपोर्ट सरकार को देते हैं। तो इसको केस स्टडी कहते हैं। इसको पूरा एक प्रोजेक्ट बना करके लोग काम करते हैं। हम लोग भी अब जैसे मान लीजिए केस स्टडी करिए, संस्कृत पाठशालाओं का क्या दुर्दशा है। यह संस्कृत से कैसा विराग, यह संस्कृत से कैसा विराग, इसके सेवक के मुख मलिन, दिन प्रतिदिन इसकी दशा दीन। अब समय नहीं यह सोने का, वो बंधु आज भी जाग जा। तो विद्यालय श्रीहीन हो गए, अध्यापक छात्र उत्साह विहीन हो गए। क्या कारण है, क्या स्थिति है। तो कितनी पाठशालाओं में अध्यापक, हमने केस लिया उत्तर प्रदेश की पाठशालाओं का, कितने में विद्यालय है, कितने में अध्यापक है, छात्र संख्या क्या है, छात्रवृत्ति क्या है, निवास की व्यवस्था क्या है, भोजन का एक सर्वेक्षण का लिस्ट तैयार किया। पब्लिकेशन, संस्कृत शोध, संस्कृत प्रकाशकों की क्या स्थिति, कितनी किताब छापते हैं, कितना बिकता है, कितना उनका आर्थिक लाभ होता है। तो हम एक रिपोर्ट दे सकते। आजकल हमारा संस्कृत के क्षेत्र में, किसी भी क्षेत्र में कोई रिपोर्ट नहीं है। दूसरे क्षेत्र में तो आप ऑनलाइन सर्वेक्षण करिए, फटाफट रिपोर्ट, हमारा कोई रिपोर्ट नहीं। तो हमें इन सब हमारे विषयों को लेकर दूसरे लोग करते हैं, लेकिन अब ये काम इसलिए नहीं होता है कि आप संस्कृत में कोई ना काम लेके जाइए तो गुरुजी कहेंगे ये भी कोई काम है, क्या करना चाहते हैं, ये एरिया नहीं, ये शास्त्रीय विषय नहीं। तो हमें इन सबको एक नए ढंग से इन शोध विषयों का निर्धारण करना। नहीं तो नौकरी में छात्र तो काम किया, लेकिन नौकरी के समय मान लीजिए कि अरे ये तो कोई शोध विषय नहीं। बहुत विद्वान लोग जब जाते हैं छात्रों के शोध पत्र का देखने, तो कहते अच्छा इन्वायरमेंटल में लिखा है, ये नहीं माना जाए। अब वो जब लिखा था तो किसी ने नहीं कहा था कि यदि आप पर्यावरण में लेख लिखेंगे तो हम शास्त्रीय शोध नहीं माने, महिला विषय में लिखेंगे तो हम शास्त्रीय शोध। तो हमें अपने इस सब को व्यापक करके और सब क्षेत्र में जो भी संस्कृत से संबंधित विषय है उनमें शोध करने की नई दृष्टि लाने की आवश्यकता है। क्योंकि बिना शोध के आज हमारे पास कोई मेथोडोलॉजी नहीं है कि हम जान पाए कि न्याय में पूरी दुनिया में कितना शोध हुआ, एक हमारे पास कैटलॉग नहीं है। तो ये सब बहुत जरूरी है करने की। हम तो ये कहते हैं कि मान लीजिए शोध हो गया, शोध के बाद तो कोई रोकने वाला नहीं, हम फिर से शोध करें, नए नए ग्रंथ लिखें, नए नए विषयों को लेकर के काम करें। अपनी तो भूमिका हम निर्धारित कर सकते हैं, नई शोध पीएचडी इसमें किया कोई बात नहीं, लेकिन रिपोर्ट बनाएंगे हम। अनेक परियोजनाएं बिना, लोग कहते हैं प्रोजेक्ट कर रहे हैं। अब प्रोजेक्ट क्या करना, प्रोजेक्ट में संस्कृत के प्रोजेक्ट में 5 लाख रुपया लेके क्या करना, ये तो ग्रंथ ही लिखना है, ग्रंथ इकट्ठा करिए, एक नया ग्रंथ लिखिए। तो इस तरीके से हमें उत्साह पूर्वक इसमें भाग लेने की जरूरत है। तत्र इतोपि एकः प्रश्नः। इदानीं वय अस्माकं कृते तु केस् स्टडी कर्तुं अनेके विषयाः ग्रन्थाः प्राप्यन्ते। इदानीं व्याकरणे अथवा न्याये कुत्रापि कर्तव्यम्, अनेके ग्रन्थाः सन्ति। किन्तु मम इतोपि तत्र किञ्चित् जिज्ञासा वर्तते। इदानीं पूर्वकाले यदा भट्टोजीदीक्षितैः वामनजयादित्यादिभिः यदा वृत्तिलिखितं सूत्रस्य उपरि, इदानीं भट्टोजीदीक्षितैः यदा लिखितं तत्र तु वामनजयादित्ययोः लेखः आसीत्, अतः तत्र केस् स्टडी वक्तुं शक्यते। किन्तु वामनजयादित्य
द्वितीयोः द्वाभ्यां यदा लिखितं वामजदित्याभ्यां तदा तु वृत्तिः नासीत्, केवलं सूत्रमासीत्, भाष्यमासीत्। तर्हि तत्र केस् स्टडि कथं वक्तुं शक्यते इति किञ्चित् प्रकाशं। भवान् वासुदेव शरण अग्रवालस्य ग्रन्थं दृष्टवान् अस्ति? पाणिनिकालीन भारतवर्ष सूत्राणि अधिकृत्य भारतवर्षस्य वर्णनं कृतवान् अस्ति। चिन्तयतु, केवलं पाणिनि सूत्राणि अधिकृत्य। सूत्रेषु तु पुराण नव केवलाः पुराण शब्दस्य केवलं ज्ञानमस्ति। पाणिनिना भारतद्वयं पुराण शब्दः प्रदर्शितः सूत्रद्वये। तेन सूत्राधारेण संपूर्ण भारतवर्षस्य इतिहासः विरचितः। सः ग्रन्थः अस्माभिः दृष्टः। अतः सूत्रम् अधिकृत्य भाष्यम् अधिकृत्य पश्यतु, भवान् सिद्धांत कौमुदीं पठतु। सिद्धांत कौमुदीं तु केवलं व्याकरण दिशा पठतु। यदि कश्चित् वैयाकरण सिद्धांत कौमुद्याः वृत्तेः ऐतिहासिकम् अध्ययनं करोति, इतिहास कंस्ट्रक्ट करोति, इतिहासस्य विषयं निर्धारयति, कोऽपि समाजशास्त्रं पश्यति, कोऽपि तत्र विज्ञानं पश्यति, यथा दृष्टिः यदि अस्ति अवश्यमेव किंचित अन्वेष्टुं शक्यते। भवान् तस्य ग्रन्थस्य अध्ययनं करोतु। पाणिनिकालीन भारतवर्ष, पश्चात् पतंजलिकालीन भारतवर्ष, बहूनि पुराणानि अधिकृत्य भारतवर्षस्य वर्णनं बहुभिः कृतमस्ति। अतः यतोहि अर्थस्य अर्थः कथं ग्राह्यः, अर्थ विषय महती समस्या अद्यत्वे कथ्यते कि हम जो अर्थ हम समझते हैं वही अर्थ हम, आपने कुछ बोला और हम जो अर्थ समझे, ग्रंथ का अर्थ समझे। अब पाणिनि तो है नहीं, आज के जो लोग अर्थ के विज्ञान का चिंतन कर रहे हैं, आधुनिक वैदेशिक लोग, वो कह रहे हैं आथर इज डेड, पाणिनि नहीं है। हम पाणिनि से थोड़ी पूछने जाएंगे कि आपने क्या लिखा। अहम यम अर्थम जानामि स एव अर्थ, इस प्रकार से विश्लेषण कर रहे हैं। तो इनको करना है। आप जो भी पद्धति अपनाना चाहते हैं वो ऐसा हो, कैसा होना चाहिए, उपयुक्त होना चाहिए, नवीन होना चाहिए, माने उसका रिजल्ट, जो रिजल्ट आप निकाले उपयुक्त हो, नवीन हो, महत्वपूर्ण हो, प्रासंगिक हो, गंभीर हो और समाज के लिए उपयोगी हो। इस प्रकार से अनेक उसके रिजल्ट कैसा होना चाहिए वो ध्यान रखना पड़ता है। जैसे कहते हैं सत्यम ब्रूयात प्रियम ब्रूयात न ब्रूयात सत्यम अप्रियम। तो रिजल्ट क्या है, आपके रिजल्ट शोध का क्या है, कुछ भी नहीं है तो कोई फायदा नहीं। हमने ऐसा सर्वेक्षण किया जिसका कोई फायदा ही नहीं, ऐसा काम किया कि कोई रिजल्ट ही, कंक्लूजन ही नहीं बन रहा। इसलिए उस दृष्टि से भी लेकिन किया जा सकता है।